कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। त्वमेव माता च पिता त्वमेव बन्धु च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव देवा। हरि ओं पात्रमध्ये स्थितं तोय ब्रह्मचिन्मयोपरि मङ्गलग्नमनसारं सर्वं पापं विभवति सर्वं कष्टं विभवति आरार्तिकं समर्पयामि शीतलीकरणं पुष्पै देवताय वन्दनमस्ताभ्यां स्वात्माभिवन्दनमारार्तिग्रहणमस्तो प्रक्षाल्य मन्त्रपुष्पाञ्जलिः। हरि ओं गजनेन दिनमय जन्तदेवास्तानि धर्माणि प्रथमाङ्गासन्नः देहनाकं महिमानः सछन्दरुद्रपूर्वे